दुर्गा द्वित्रिंश नाम माला। दुर्गा दुर्गति समनी, दुर्गा पद्मिनी वारिणी, दुर्गमच्छेदिनी, दुर्ग साधिनी, दुर्गनाशिनी, दुर्गतोधारिणी, दुर्गनिहंत्री, दुर्गमापहा, दुर्गम ज्ञानदा, दुर्ग दैत्यलोक दवानला, दुर्गमा दुर्गमात्मस्वरूपिणी, दुर्गमार्गप्रदा, दुर्गम विद्या, दुर्गमाश्रिता, दुर्गम ज्ञान संस्थाना, दुर्गम ध्यान भासनी, दुर्गमोहा, दुर्गमगा, दुर्गमार्थ स्वरूपिणी, दुर्गमासुर संहंत्री, दुर्गमायुध धारिणी, दुर्गमांगी, दुर्गमता, दुर्गम्या, दुर्गमेश्वरी, दुर्गभीमा, दुर्गभामा, दुर्गभा, दुर्गधारिणी। नामावली मीमां यस्तु दुर्गाया मम मानवः पठेत सर्वभयान् मुक्तो भविष्यति न संशयः। कोनो तरहक भयसँ मुक्ति चाही तऽ ई द्वात्रिंशना मालाके पाठ करऽके चाही।